श्री शिक्षाष्टकम्। चेतो दर्पणमार्जनम् भव महादावाग्नि निर्वापणम्, श्रेयः कैरव चंद्रिका वितरणम्, विद्यावधु जीवनम्, आनन्दाम्बुधिवर्धनम्, प्रतिपदम् पूर्णामृतास्वादनम्, सर्वात्मस्नपनम् परम् विजयते श्रीकृष्ण संकीर्तनम्। नाम्ना मकारि बहुधा निज सर्वशक्ति तत्रार्पिता नियमितः स्मरणेन कालः, एतादृशी तव कृपा भगवन् ममापि, दुर्दैवमीदृशमिहा जनिनानुरागः। तृणादपि सुनीचेन तरोरपि सहिष्णुना, अमानेन मानदेन कीर्तनीयः सदा हरिः। न धनं न जनं न सुन्दरीं कवितां वा जगदीश कामये, मम जन्मनि जन्मनीश्वरे भवताद् भक्तिरहेतुकी त्वयि। अयि नन्दतनुज किङ्करं पतितं मां विषमे भवाम्बुधो, कृपया तव पादपङ्कजस्थितधूलिसदृशं विचिन्तय। नयनं गलदश्रुधारया वदनं गद्गदरुद्धया गिरा, पुलकैर्निचितं वपुः कदा तव नाम ग्रहणे भविष्यति। युगायितं निमिषेण चक्षुषा प्रावृषायितं, शून्यायितं जगत्सर्वं गोविन्द विरहेण मे, आश्लिष्य वा पादरतांपि नष्टुमा, मदर्शनान् मर्महतां करोतु वा, यथा तथा वा विदधातु लम्पटो, मत्प्राणनाथस्तु स एव नापरः।